श्री अष्टलक्ष्मी स्तोत्रम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मि सदा पालय माम्। अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजितशीघ्रफलप्रदज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुरगपदादिसमावृतपरिजनमण्डितलोकनुते हरिहर ब्रह्मसुपूजितसेविततापनिवारिणि पादयुते जय जय हे मधुसूदनकामिनि गजलक्ष्मीरूपेण पालय माम्। अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधिलोकहितैषिणि स्वरसप्तविभूषितगाननुते सकलसुरासुरदेवमुनीश्वरमानववन्दितपादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चितकुङ्कुमधूसरभूषितवासितवाद्यनुते कनकधरास्तुतिवैभववन्दितशङ्करदेशिकमान्यपदे जय जय हे मधुसूदनकामिनि विजयलक्ष्मि सदा पालय माम्। प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषणशान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदनकामिनि विद्यालक्ष्मि सदा पालय माम्। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि दुन्दुभिनादसुपूर्णमये घुम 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 शङ्खनिनादसुवाद्यनुते वेदपुराणेतिहाससुपूजितवैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय माम्। श्रीमहालक्ष्म्यै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु या अन्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियम्। मनसः काममाकूतिं वाचः सत्यमशीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्लीतवस मे गृहे। निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुह्यदाज्यमन्वहम्। सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीलक्ष्मीकवचम्। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु। विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयदात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयङ्करी महोदरी। कृष्णपारायणा देवी श्रीकृष्णमनमोहिनी। जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धं विमुञ्चतु। कवचं तन्महापुण्यं यः पठेद्भक्तिसंयुतः। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। कवचस्यास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं। भूर्जपत्रे समालिख्य रोचनाकुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं। मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत्। धारयेद्यदि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतो भक्त्या स एव विष्णुवद्भवेत्। मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेदपि सर्वपापविमुक्तस्तु लभते परमां गतिं। सङ्कटे विपदे घोरे तथा च गहने वने। राजद्वारे च नौकायां तथा च रणमध्यतः। पठनाद्धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि। सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं। शृणुयाद्यः शुद्धबुद्ध्या। द्वौ मासौ विप्रवक्त्रतः। सर्वान् कामानवाप्नोति सर्वबन्धाद्विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि। रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः। लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्या शक्तिः सदा लक्ष्मीर्भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसेद्ध्रुवम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये। मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते। पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते। जय जय हे मधुसूदनकामिनि आदिलक्ष्मि सदपालय माम्। अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये। क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते। मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते। जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि सदपालय माम्। जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये। सुरगणपूजितशीघ्रफलप्रदज्ञानविकासिनि शास्त्रनुते। भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते। जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि सदपालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये। रथगजतुरगपदादिसमावृतपरिजनमण्डितलोकनुते। हरिहरब्रह्मसुपूजितसेविततापनिवारिणि पादयुते। जय जय हे मधुसूदनकामिनि गजलक्ष्मीरूपेण पालय माम्। अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये। गुणगणवारिधिलोकहितैषिणि स्वरसप्तविभूषितगाननुते। सकलसुरासुरदेवमुनीश्वरमानववन्दितपादयुते। जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये। अनुदिनमर्चितकुङ्कुमधूसरभूषितवासितवाद्यनुते। कनकधरास्तुतिवैभववन्दितशङ्करदेशिकमान्यपदे। जय जय हे मधुसूदनकामिनि विजयलक्ष्मि सदपालय माम्। प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये। मणिमयभूषितकर्णविभूषणशान्तिसमावृतहास्यमुखे। नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते। जय जय हे मधुसूदनकामिनि विद्यलक्ष्मि सदपालय माम्। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि दुन्दुभिनादसुपूर्णमये। घुम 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 शङ्खनिनादसुवाद्यनुते। वेदपुराणेतिहाससुपूजितवैदिकमार्गप्रदर्शयुते। जय जय हे मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय माम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं। श्रियं देवीमुपहवये। श्रीर्मा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु या अन्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपभये श्रियं। मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्लीतवस मे गृहे निज देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं। यः शुचिः प्रयतो भूत्वा जुह्यदाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु। विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपारायणा देवी श्रीकृष्णमनमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद्भक्तिसंयुतः। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् कवचस्यास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं। भूर्जपत्रे समालिख्य रोचनाकुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत्। धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद्भवेत्। मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेदपि सर्वपापविमुक्तस्तु लभते परमां गतिं। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः। पठनाद्धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं। शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासौ विप्रवक्त्रतः सर्वान् कामानवाप्नोति सर्वबन्धाद्विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः। लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्या शक्तिः सदा लक्ष्मीर्भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसेद्ध्रुवम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मि सदा पालय माम्। अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजितशीघ्रफलप्रदज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुरगपदादिसमावृतपरिजनमण्डितलोकनुते हरिहर ब्रह्मसुपूजितसेविततापनिवारिणि पादयुते जय जय हे मधुसूदनकामिनि गजलक्ष्मीरूपेण पालय माम्। अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधिलोकहितैषिणि स्वरसप्तविभूषितगाननुते सकलसुरासुरदेवमुनीश्वरमानववन्दितपादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चितकुङ्कुमधूसरभूषितवासितवाद्यनुते कनकधरास्तुतिवैभववन्दितशङ्करदेशिकमान्यपदे जय जय हे मधुसूदनकामिनि विजयलक्ष्मि सदा पालय माम्। प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषणशान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदनकामिनि विद्यलक्ष्मि सदा पालय माम्। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि दुन्दुभिनादसुपूर्णमये घुम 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 शङ्खनिनादसुवाद्यनुते। वेदपुराणेतिहाससुपूजितवैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय माम्। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु। विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपारायणा देवी श्रीकृष्णमनमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद्भक्तिसंयुतः। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। कवचस्यास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं। भूर्जपत्रे समालिख्य रोचनाकुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत्। धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद्भवेत्। मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेदपि सर्वपापविमुक्तस्तु लभते परमां गतिं। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः। पठनाद्धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं। शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासौ विप्रवक्त्रतः सर्वान् कामानवाप्नोति सर्वबन्धाद्विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः। लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्या शक्तिः सदा लक्ष्मीर्भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसे ध्रुवम्। सुमनसवन्दितसुन्दरि माधविचन्द्रसहोदरि हेममये मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते। पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मि सदा पालय माम्। अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते। मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजितशीघ्रफलप्रदज्ञानविकासिनि शास्त्रनुते। भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते। जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि सदपालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुरगपदादिसमावृतपरिजनमण्डितलोकनुते। हरिहर ब्रह्मसुपूजितसेविततापनिवारिणि पादयुते। जय जय हे मधुसूदनकामिनि गजलक्ष्मीरूपेण पालय माम्। अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुडगडवारिधिलोकहितैषिणि स्वरसप्तविभूषितगाननुते। सकलसुरासुरदेवमुनीश्वरमानववन्दितपादयुते। जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चितकुङ्कुमधूसरभूषितवासितवाद्यनुते। कनकधरास्तुतिवैभववन्दितशङ्करदेशिकमान्यपदे। जय जय हे मधुसूदनकामिनि विजयलक्ष्मि सदपालय माम्। प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषणशान्तिसमावृतहास्यमुखे। नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते। जय जय हे मधुसूदनकामिनि विद्यलक्ष्मि सदपालय माम्। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि दुन्दुभिनादसुपूर्णमये घुम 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 शङ्खनिनादसुवाद्यनुते। वेदपुराणेतिहाससुपूजितवैदिकमार्गप्रदर्शयुते। जय जय हे मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय माम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु या अन्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपभये श्रियं। मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्लीतवस मे गृहे। निजदेवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुह्यदाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु। विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपारायणा देवी श्रीकृष्णमनमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद्भक्तिसंयुतः। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। कवचस्यास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं। भूर्जपत्रे समालिख्य रोचनाकुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत्। धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद्भवेत्। मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेदपि सर्वपापविमुक्तस्तु लभते परमां गतिं। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः। पठनाद्धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं। शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासौ विप्रवक्त्रतः सर्वान् कामानवाप्नोति सर्वबन्धाद्विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः। लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्या शक्तिः सदा लक्ष्मीर्भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसेद्ध्रुवम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते। पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मि सदपालय माम्। अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि सदपालय माम्। जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजितशीघ्रफलप्रदज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि सदपालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुरगपदादिसमावृतपरिजनमण्डितलोकनुते हरिहर ब्रह्मसुपूजितसेविततापनिवारिणि पादयुते जय जय हे मधुसूदनकामिनि गजलक्ष्मीरूपेण पालय माम्। अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधिलोकहितैषिणि स्वरसप्तविभूषितगाननुते सकलसुरासुरदेवमुनीश्वरमानववन्दितपादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चितकुङ्कुमधूसरभूषितवासितवाद्यनुते कनकधरास्तुतिवैभववन्दितशङ्करदेशिकमान्यपदे जय जय हे मधुसूदनकामिनि विजयलक्ष्मि सदपालय माम्। प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषणशान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदनकामिनि विद्यलक्ष्मि सदपालय माम्। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि दुन्दुभिनादसुपूर्णमये घुम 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 शङ्खनिनादसुवाद्यनुते वेदपुराणेतिहाससुपूजितवैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय माम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु या अन्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियम्। मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्लीतवसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं। यः शुचिः प्रयतो भूत्वा जुह्यदाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु। विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपारायणा देवी श्रीकृष्णमनमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद्भक्तिसंयुतः। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। कवचस्यास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं। भूर्जपत्रे समालिख्य रोचनाकुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत्। धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद्भवेत्। मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेदपि सर्वपापविमुक्तस्तु लभते परमां गतिं। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः। पठनाद्धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं। शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासौ विप्रवक्त्रतः सर्वान् कामानवाप्नोति सर्वबन्धाद्विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः। लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके। स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्या शक्तिः सदा लक्ष्मीर्भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसेद्ध्रुवम्। इति श्री लक्ष्मीकवचं सम्पूर्णम्।